शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सरल संस्कृत गीता श्रवणाय सर्वेषां स्वागतम्। वयम् इदानीम् अष्टमाध्यायं पठामः। अष्टमाध्याये आब्रह्म भुवनाल्लोकाः इत्ययं श्लोकः अस्माभिः पठितः। अत्र विषयः कः इत्युक्ते मरणानन्तरं के के लोकाः कीदृशैः जनैः अथवा साधकैः कीदृशैः कीदृशैः जनैः के के लोकाः प्राप्यन्ते इति अत्र विषयः। अत्र ब्रह्मप्राप्त्यर्थं किं करणीयं, पुनः पुनः पुनरावर्तिनः, सर्वे लोकाः पुनरावर्तिनः खलु। आ ब्रह्मभुवनात् इत्युक्ते ब्रह्मलोकं ब्रह्मलोकेन सह इति, ब्रह्मलोकेन सह ब्रह्मलोकसहिताः, ब्रह्मलोकसहिताः सर्वे लोकाः अपि पुनरावर्तिनः। लोकाः पुनरावर्तिनः इत्युक्ते जनाः तत्र गत्वा पुनरागच्छन्ति इति, लोकाः अत्र नागच्छन्ति, वयमेव तत्र गत्वा किञ्चित् कालं पुण्यफलम् अनुभूय पुनः आगच्छामः इति, पुनः आगच्छामः, पुनः आगच्छामः इत्युक्ते जन्म प्राप्तिः भवति इति। अत्र यदि परं ब्रह्म प्राप्तव्यं चेत् किं करणीयम् इत्यपि अत्र वक्तव्यं खलु। अत एव श्रीकृष्णः पुनः वदति अनन्तरश्लोके ब्रह्मलोकः इति उक्तः खलु। ब्रह्मलोक इत्युक्ते सर्वेभ्यः लोकेभ्यः उत्कृष्टः लोकः इति, उत्कृष्टतमः इति न, उत्कृष्टः लोकः। उत्कृष्टतमं प्राप्तव्यं स्थानम् इत्युक्ते तत् परमात्मणा सह ऐक्यमेव, तत् अर्थात् परब्रह्मणि एव लयं गमनमेव तत्र प्रकृष्टतमम्। अत्र ब्रह्मलोकः सर्वेभ्यः अन्येभ्यः तेषाम् अन्यलोकानाम् अपेक्षया उत्कृष्टः इति अस्माभिः दृष्टः। ब्रह्मलोकः कीदृशः, कालपर्यन्तः कीदृशः, कालपरिमितिः कीदृशी इत्यादि विषये अनन्तरश्लोके श्लोकः सप्तदश श्लोकः वदति। श्रीनिवास कृपया पठतु। तथैव सहस्रयुगपर्यन्तम् अहर्यत् ब्रह्मणो विदुः रात्रिं युगसहस्रान्ताम् देहोरात्रविदो जनाः। तत्र पदविभागं पश्यामः चेत् सहस्रयुगपर्यन्तम् इति एकं पदम्, अहः यत् ब्रह्मणः विदुः यत् ब्रह्मणः अहः तद्विदुः, अहः यत् ब्रह्मणः विदुः। ब्रह्म इत्युक्ते न तु सत्यं ज्ञानमनन्तं ब्रह्म, अपि तु चतुर्मुखब्रह्म, अत्र चतुर्मुखब्रह्म अथवा हिरण्यगर्भः इति वदामः खलु तस्य, अहः यत् ब्रह्मणः विदुः। रात्रिं युगसहस्रान्ताम् इति एकमेव पदम्, युगसहस्रान्तं युगसहस्रान्तां, रात्रिः इति स्त्रीलिङ्गशब्दः खलु, युगसहस्रान्तां रात्रिं, युगसहस्रान्तां रात्रिं ते अहोरात्रविदः, अहोरात्रविदः इति पुनः एकमेव पदम्, अहोरात्रविदः, अहोरात्रं जानन्ति इति अहोरात्रविदः। अहोरात्रम् इत्युक्ते अहश्च रात्रिश्च मिलित्वा अहोरात्रम् इति, अहः रात्रिश्च, अहः रात्रिश्च मिलित्वा अहोरात्रम्, अहोरात्रं जानन्ति इति अहोरात्रविदः, अहोरात्रविदाः जनाः। के कीदृशाः इत्युक्ते अस्माकं पञ्चाङ्गकर्तारः, अस्माकं कालज्ञाः सन्ति खलु, ये जनाः सृष्ट्यब्दाः इति पञ्चाङ्ग, यदि वयम् अस्माकं पञ्चाङ्गं पश्यामः चेत् सृष्ट्यब्दाः इति एकं वाक्यं भवति तत्र, तत्र एतानि संवत्सराणि जातानि सृष्टि आरभ्य संवत्सराः जाताः इति अत्र वयं पश्यामः। तादृशाः पण्डिताः कालज्ञाः अथवा ज्योतिषज्ञाः अथवा ज्योतिषशास्त्रपण्डिताः एवं तादृशाः किं वदन्ति, तादृशाः किं जानन्ति, अहोरात्रविदो जनाः एवं विदुः जानन्ति, किं जानन्ति इत्युक्ते ब्रह्म यत् ब्रह्मणः अहः यत्
यत् ब्रह्मणः अहः अहः इत्युक्ते डे अहः यत् ब्रह्मणः डे इति वर्तते तस्य कालपरिमितिः की का इत्युक्ते अस्माकं कालगणना अन्या देवानां कालगणना अन्या अत्र ज्ञातव्यं किमिति चेत् अस्माकं कालगणना कथं भवति अहोरात्रगणना कथं भवति भूमेः परिभ्रमणवशात् भूमिः यदा आत्मानं एकवारं आत्मानं भ्रमन् पुनः सूर्यं परितः भ्रमति खलु आत्मनः परिभ्रमणम् अत्र तद्विषये किं भवति यदा सूर्यं परितः भ्रमणं करोति आत्मनः अपि आत्मप्रदक्षिणं करोति अपि आत्मप्रदक्षिणं कुर्वन्ती भूमिः सूर्यस्य प्रदक्षिणं करोति एवम् आत्मनः प्रदक्षिणं करणसमये आत्मप्रदक्षिणं करणसमये किं भवति एकस्मिन् पार्श्वे सूर्यकान्तिः भवति अन्यस्मिन् प्रान्ते सूर्यकान्तिः न भवति यदा सूर्यकान्तिः सूर्यरश्मिः भवति तदा वयम् अहः इति वदामः यदा सूर्यरश्मिः न भवति न पतति तदा रात्रिः इति वदामः एवम् अस्माकं कालगणना वर्तते अहोरात्रम् इति एवमेव भवति अद्य प्रारम्भ अद्य प्रातरारभ्य श्वः प्रातपर्यन्तम् एकम् अहोरात्रम् इति वदामः एकम् अहोरात्रम् एवं ब्रह्मणः अहोरात्रं कथम् इत्युक्ते अस्माकं कालगणना एकान्य वर्तते अस्माकं कालगणनेन संवत्सरं भवति खलु संवत्सरः भवति संवत्सर अस्माकं संवत्सराणि कति संवत्सराणि तत्र ब्रह्मणः दिनम् इत्युक्ते अस्माकं गणनायां युगम् इत्यपि वर्तते वयमिदानीं कलियुगे स्मः कलियुगे प्रथमपादीजं भूद्वीपे व्रतवर्षे इत्येव वयम् अस्माकं पूजासमये सङ्कल्पेषु वदामः एवं श्वेतवराहकल्पे वै वस्वतमान्तरे मन्वन्तरे कलियुगे प्रथमपादे इत्येवं वदामः खलु कलियुगस्य प्राक् किमासीत् द्वापरयुगः आसीत् द्वापरयुगान्ते श्रीकृष्णः आसीत् इति वयं सर्वे जानीमः द्वापरयुगस्य प्राक् किम् आसीत् त्रेतायुगः आसीत् तस्मिन् युगे श्रीरामः एव उत्तमपुरुषः आसीत् उत्तमपुरुषः अन्ते अर्थात् अन्ये जनाः अपि आसन् श्रीरामः तत्र प्रख्यातः पुरुषः ततः प्राक् किम् आसीत् इत्युक्ते कृतयुगः आसीत् कृतयुगस्य राजानः अनेके जनाः सन्ति हरिश्चन्द्रः नलः इत्यादि राजानः मान्धाता इत्यादि राजानः अनेके सन्ति एवं कृतयुगः कृत त्रेता द्वापर कलि इति चत्वारः विभागास्सन्ति खलु अत्रापि वयं कृतयुगः कृतयुगं द्वापरयुगं त्रेतायुगं द्वापरयुगमिति वदामः अत्र चत्वारि युगानि मिलित्वा एकं महायुगमिति भवति चत्वारि युगानि मिलित्वा एकं महायुगं भवति तादृश युगानि युगसहस्रं यदि वयं स्वीकुर्मः चेत् अस्माकं कालपरिमितिः कलियुगं द्वापरयुगं किं तत्र त्रेतायुगं कृतयुगं चत्वारि मिलित्वा एकं युगम् इति स्वीकृत्य तादृशानि युगानि यदि सहस्रयुगानि भवन्ति चेत् सहस्रं युगानि भवन्ति चेत् तत् सः कालपरिमितिः ब्रह्मणः एकं दिनं ब्रह्मणः एकं दिनम् एवं भवति इति क्याल्कुलेशन् कुर्वन्तु गणनां यदि कर्तुम् इच्छामः चेत् अस्माकं षष्ट्युत्तरत्रिशतं दिनानि सन्ति खलु एवं षष्ट्युत्तरत्रिशतं दिनानि ब्रह्मणः संवत्सरकालः परन्तु ब्रह्मणः संवत्सरकालविषये इदानीं चिन्ता नास्ति चिन्ता मास्तु ब्रह्मणः दिनविषये एव चिन्ता अस्ति कस्मात् कारणात् इत्युक्ते ब्रह्मणः दिने एव ब्रह्मणः अहोरात्रसमये एव ब्रह्मणः दिवसः इत्युक्ते सृष्टेः उत्पत्तिः स्थितिः इति ब्रह्मणः निद्रावस्था इत्युक्ते सृष्टेः प्रलयः इति प्रलयः इत्युक्ते अस्माकं विषये अपि दैनन्दिनप्रलयः इति वदामः दैनन्दिन अस्माकं विषये अपि दैनन्दिनप्रलयः कदा भवति अस्माकं जीवने वयं तिस्रः अवस्थाः पश्यामः तिस्रः अवस्थाः इत्युक्ते जाग्रदवस्था स्वप्नावस्था सुषुप्ति अवस्था इति जाग्रदवस्थायां सर्वे विषयाः अस्माकं पुरतः कृष्णः इन्द्रियाणां पुरतः सन्ति विद्यन्ते वयं पश्यामः जाग्रदवस्थायां एवमेव निद्रावस्थायां किं भवति स्वप्नावस्थायां मनः स्वप्नप्रपञ्चं निर्माति खलु तत्रापि विषयास्सन्ति तत्रापि मनुष्यास्सन्ति तत्र तेषाम् अन्तःकरणानि सन्ति तत्रापि सत्य तदानीमपि स्वप्नसमये सत्यमिव भाति
यदा यथा वयं जागृदवस्थायाम् एतत् सर्वं सत्यमिति चिन्तयामः, स्वप्नकाले स्वप्नमपि सत्यमित्येव चिन्तयामः, एवं स्वप्नावस्थायाम् अपि मनः तत् स्वकार्यं करोति. मनः कथं लीनं भवति इत्युक्ते सुषुप्तौ लीनं भवति. मनः सुषुप्तौ लीनं गत्वा कुत्र गच्छति? हृदि गच्छति इति वयं पठामः. पुरीतत् इति नाडी अस्ति, पुरीतत् नाड्य नाड्य नाडीद्वारेण हृदि किञ्चित् लीनं भवति इति, पुनः उत्थानं तस्य उत्थानं भवति इति. एवं वयं शृणुमः यदा मनः सुषुप्ति स्थाने सुषुप्तिस्थाने इत्युक्ते सुषुप्तिं गच्छति, तदानीं कुत्र किं जातं? तत्र किमपि दृश्यं नास्ति. तत्र किमपि यदा यथा अस्माकं पुरतः इदानीं दृश्यं वर्तते, यदा यदा यथा स्वप्नावस्थायामपि स्वप्नदृश्यानि वर्तन्ते, तथा सुषुप्त्यवस्थायां दृश्यं किमपि न भवति. तस्य नाम दैनन्दिनलयः इति वदामः. दैनन्दिनम् इत्युक्ते दिनं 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 प्रतिदिनम् अनुभवामः वयं. प्रतिदिनं सुषुप्त्यवस्थां लयम् अनुभवामः. एवमेव ब्रह्मणः सुषुप्ति अवस्था कीदृशी इत्युक्ते, ब्रह्मणः सुषुप्त्यवस्थायां किं भवति इत्युक्ते, प्रपञ्चस्य प्रलयः, प्रपञ्चस्य लयः इति. प्रपञ्चस्य लयः इति इत्युक्ते किं भवति? वयं सर्वे जनाः, सर्वे जनाः, सर्वे प्राणिनः, सर्वेषां प्राणिनां, प्राणिनः इत्युक्ते न केवलं मनुष्याः अपि तु सर्वे जन्तवः अपि, सर्वेषां प्राणिनाम् अन्तःकरणानि सन्ति खलु. तेषां किं भवति इत्युक्ते, ते सर्वेपि जीवाः एव, सर्वे प्राणिनः जीवाः एव, तेषाम् अन्तःकरणानि किं भवन्ति? तत्र लीनं गच्छन्ति, न नश्यन्ति, न तु नश्यन्ति, लीनं गच्छन्ति. यथा अस्माकं सुषुप्त्यवस्थायाम् अस्माकं पुरतः विद्यमानानि दृश्यानि सर्वाण्यपि लीनं गच्छन्ति, तथैव ब्रह्मणः सुषुप्त्यवस्थायाम् एतत् सर्वमपि लीनं गच्छति, लीनं गच्छन्ति, एतत् सर्वं लीनं गच्छति, अथवा एते प्राणिनः अथवा लिङ्गशरीराणि सर्वाण्यपि तत्र लीनं गच्छन्ति इति अत्र किं वक्तुं शक्नुमः? प्रतिपादनं अथवा उपपादनं, प्रतिपादनं हैपोथिसिस्, आङ्ग्लभाषायां हैपोथिसिस् इति वक्तुं शक्नुमः. न कश्चित् तस्य प्रूफ् कर्तुं न शक्नुमः, प्रूफ् कर्तुं न शक्नुमः, प्रूफ् करोतु इत्युक्ते न वक्तुं शक्नुमः. ब्रह्म इत्युक्ते सत्यं ज्ञानम् अनन्तं ब्रह्म इति तत्र विचारः वर्तते शास्त्रीयरीत्या. एवं किं तत्र चैतन्यम् इत्युक्ते चैतन्यम् अनादिः, चैतन्यस्य नाशः न भवति इत्यादिकं सर्वमपि शास्त्रोक्तरीत्या वयं तत्र शास्त्रविचारं कर्तुं शक्नुमः. परन्तु अस्मिन् विषये शास्त्रविचारं कर्तुं न शक्नुमः. तत्र किञ्चित् तत्र विश्वसनीयं भवति, विश्वस्तव्यं भवति. हैपोथिसिस् रूपेण उक्तम्. कस्मात् कारणात् उक्तम् इत्युक्ते, तत्र ब्रह्म इत्युक्ते निर्गुणं ब्रह्म खलु. सृष्टिः कथं भवति? अनादिः अस्ति. अनादि इत्युक्ते कालगणना कथं करणीया? कालगणना इत्युक्ते न तु लिनियर् कालगणना न भवति, रेखा सरलरेखा रूपेण कालगणना न भवति इति मया पूर्वम् उक्तं खलु. लिनियर् कान्सेप्ट् आफ् टैम् इति न भवति. कथं तर्हि कथं करणीयं? तर्हि सैक्लिकल् रूपेण करणीयम्, एकं सैकिल् एकं चक्ररूपेण, अनन्तरम् अन्यत् चक्रम्, अनन्तरम् अन्यत् चक्रम्, एवं कालगणना चक्ररूपेण भवति. सैक्लिकल् कान्सेप्ट् आफ् टैम्. अत एव लाजिकल् हैपोथिसिस् रूपेण एव उक्तं, न तु मूर्खपद्धत्या. लाजिकल् रूपेण एव किमपि अत्रापि किमपि तर्कं वर्तते, परन्तु हैपोथिसिस् इति वक्तुं शक्नुमः. अत्र किं वदन्ति? ब्रह्मणः अहः कालः इत्युक्ते ब्रह्मणः दिनं कियत्कालपर्यन्तं वर्तते इत्युक्ते सहस्रयुगपर्यन्तम् अहः यत् ब्रह्मणः विदुः. सहस्रयुगपर्यन्तं, सहस्रयुगम् इत्युक्ते सहस्राणि युगानि पर्यन्तः. पर्यन्तशब्दस्य शङ्कराचार्याः पर्यवसानम् इति लिखन्ति. पर्यवसानं सहस्र पर्यवसानं यस्य अह्नः तत् पर्य सहस्रयुगा सहस्राणि युगानि पर्यन्तः पर्यवसानम् अर्थात् तत् ड्यूरेशन् सो मच् आफ् ड्यूरेशन् पर्यवसानं यस्य अह्नः तत् तत् अह्नः परिमाणम् अथवा कालपरिमाणं किम् इत्युक्ते सहस्रयुगपर्यन्तम् अस्माकं गणनया सहस्राणि युगानि भवन्ति चेत् सहस्राणि महायुगानि भवन्ति चेत् तत्र ब्रह्मणः एकं दिनं वर्तते. जागृतावस्था स्वप्नावस्था मिलित्वा इति चिन्तनीयम्. अर्थात्
सुषुप्ति अवस्थायामेव सर्वं लीनं भवति खलु. अत एव रात्र्यागमे अनन्तरं च सहस्रयुगपर्यन्तम् अहः यत् ब्रह्मणः विदुः, यत् ब्रह्मणः अहः वर्तते तद्विषये पण्डिताः किं विदुः अथवा किं जानन्ति इत्युक्ते, अहः अस्माकं गणनय मनुष्याणां कालगणन रीत्या सहस्रयुगपर्यन्तं भवति. सहस्राणि युगानि अस्माकं भवन्ति चेत् ब्रह्मणः एकं दिनं वर्तते इति. अनन्तरं च रात्रिः समकालमेव भवति, रात्रिः समकालमेव भवति इति. युगसहस्रान्तां, युगसहस्रम् इत्युक्ते युगानां सहस्रं, युगसहस्रं युगानां सहस्रं युगसहस्रं युगसहस्रमेव अन्तः यस्य, अन्तः इति न अन्त युगसहस्रम् अन्तः यस्याः सा रात्रिः, रात्रि रात्रि इति स्त्रीलिङ्गशब्दः खलु. युगसहस्रमेव अन्तम् अन्तः, युगसहस्रमेव अन्तं यस्याः रात्र्याः सा रात्रिः इति. तादृशी रात्रिः रात्रिं युगसहस्रान्तां, समकालः एव. अस्माकं गणनया सहस्र महायुगानि एकं दिनम्, अस्माकं गणनया सहस्रं युगा महायुगानि एका रात्रिः इति अत्र विषयः. रात्रिं युगसहस्रान्तां विदुः, विदुः इति अत्रापि अन्वयः. ते अहोरात्रविदो जनाः, अहोरात्रविदः, अहोरात्रं ये जानन्ति, अहः रात्रिश्च अहोरात्रम्, अहोरात्रं ये जनाः जानन्ति, ये पण्डिताः जानन्ति, ते एवं विदुः इति. एवम् अनन्तरश्लोके अनन्तरं किं भवति, तस्मिन् समये किं भवति इति अनन्तरश्लोके उक्तम्. अनन्तरश्लोकं कृपया पठतु श्रीनिवास. अव्यक्ताद् व्यक्तयः सर्व. तथैव आचार्य. अव्यक्ताद् व्यक्तयः सर्वाः प्रभवन्त्यः रागमे, रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके. उत्तमम्. तत्र पदविभागम् एवमस्ति, अव्यक्तात् व्यक्तयः सर्वाः, सर्वाः व्यक्तयः प्रभवन्ति अहरागमे, अहरागमे प्रभवन्ति अहरागमे इति सन्धि समासः अपि. अह्नः आगमः, अहरागमः इति अह्नः आगमः, दट् ईस् द अरैवल् द डे. अह्नः आगमः, आगमः इत्युक्ते अरैवल्, अह्नः आगमः अहरागमः. अहरागमे इति सप्तमी, अहरागमे प्रभवन्ति, अहरागमे सर्वाः व्यक्तयः प्रभवन्ति. कस्मात् प्रभवन्ति इत्युक्ते अव्यक्तात् व्यक्तयः सर्वाः अपि प्रभवन्ति इति एकं वाक्यम्. रात्र्यागमे प्रलीयन्ते, पुनः रात्र्यागमे, रात्र्याः आगमः, रात्र्यागमः, रात्र्याः आगमः अर्थात् अरैवल् आफ् नैट्, नैट् फाल् इति वदामः. रात्र्याः आगमः, रात्र्या रात्र्यागमे अर्थात् ब्रह्मणः निद्राकाले, ब्रह्मणः जाग्रदवस्थायाम् अथवा ब्रह्मणः कार्यकरणसमये, अन्तःकरणं यावत्पर्यन्तं कार्यं करोति तावत्पर्यन्तं, रात्र्यागमे प्रलीयन्ते, प्रलीयन्ते इत्युक्ते तिरोभवन्ति, प्रलीयन्ते तिरोभवन्ति, नाशनं न गच्छन्ति. जीवाः अपि किं तत्र जीवः इत्युक्ते चैतन्यं, तत्र नाशः न भवति. अन्तःकरणानां नाशः भवति, अन्तःकरणानां नाशः कथं भवति, अन्तःकरणानां विलयः कथं भवति इत्युक्ते, यदा मनुष्यः ब्रह्मज्ञानं प्राप्नोति तदानीम् अहम् इति बुद्धिः नश्यति खलु. यदा अहम्, अहम् इति भावना नश्यति तदानीं यावत्पर्यन्तम् अहम् इति भावना वर्तते तावत्पर्यन्तं लिङ्गशरीरमपि वर्तते. लिङ्गशरीरं यदा वर्तते तदा स्थूलमपि, स्थूलशरीरमपि निर्माति. एवं यदा अहं विनश्यति तदा लिङ्गशरीरमपि तत्र पञ्चभूतेषु लयं गच्छति. एवं मनोबुद्ध्यङ्क इन्द्रियाणि, इन्द्रियाणि सर्वाण्यपि पञ्चभूतेषु लयं गच्छन्ति, अस्माकम् अन्तःकरणमपि पञ्चभूतेषु लयं गच्छति इति अत्र विषयः. परन्तु अत्र तत्र नाशं न गच्छन्ति, ब्रह्मणि एव तत्र लीनं गच्छन्ति. लीनं गत्वा पुनः अहरागमे, इदानीं मम प्रातःकालः, मम प्रातःकाले मम प्रपञ्चः, मम पुरतः मम प्रपञ्चम् अहं सृजामि. अनन्तरं च रात्र्यागमे प्रपञ्चस्य लयः भवति. अनन्तरं श्वः प्रभाते किं भवति, श्वः प्रभाते पुनः अहं सृजामि. एवमेव ब्रह्मणः विषये अपि, ब्रह्मणः विषये अपि अव्यक्ताद् व्यक्तयः सर्वाः प्रभवन्ति. अत्र अव्यक्तशब्दस्य अर्थः अन्यः.
सामान्यतया वयम् अव्यक्तशब्देन किं स्वीकुर्मः? अव्यक्तम् इत्युक्ते माया विद्या ज्ञानम् इति स्वीकुर्मः खलु. तत्र व्याख्याकाराः लिखितवन्तः विशेषरूपेण अत्र अव्यक्तशब्देन माया न स्वीकर्तव्या इति लिखितवन्तः. अनन्तर शङ्कराचार्याः किं लिखन्ति इत्युक्ते अव्यक्तं प्रजापतेः स्वापावस्था. स्वापावस्था इत्युक्ते निद्रावस्था इति, सुषुप्त्यवस्था इति स्वीकर्तव्या. अव्यक्तं प्रजापतेः स्वापावस्था. तस्मात् अव्यक्तात् व्यक्तयः, व्यक्तः इत्युक्ते स्थावरजङ्गमलक्षणाः, स्थावराणि जङ्गमानि यानि भूतानि सन्ति तानि सर्वाण्यपि अत्र स्वीकर्तव्यानि भवन्ति अव्यक्तात्. अनन्तरं च अस्मिन् विषये नीलकण्ठः किं लिखति इत्युक्ते अत्र दैनन्दिनसृष्टिप्रलय प्रलय प्रलय प्रलययोः प्रकृतत्वात् अव्यक्तशब्देन न अव्याकृतं वियदादिकारणम् इह ग्राह्यं. वियदादिकारणम् इत्युक्ते अव्यक्तं माया इति वदामः खलु, माया अत्र न ग्राह्य. मधुसूदनसरस्वती अपि एवमेव वदति किमत्र दैनन्दिनसृष्टिप्रल प्रलययोरेव वक्तुम् उपक्रान्तत्वात् तत्र च तत्वा आकाशादीनां च सत्त्वात् अन्यत् कारणमपि ददाति. आकाशादीनां च सत्त्वात् अस्मिन् प्रलये केवलम् अन्तःकरणानि भूतानाम् अन्तःकरणानि एव तत्र लयं गच्छन्ति, परन्तु आकाशादीनि तिष्ठन्ति एव. आकाशादि महाभूतानि तिष्ठन्ति एव. अत एव सम्पूर्णप्रलयः नास्ति, सृष्टेः सम्पूर्णसृष्टेः प्रलयः नास्ति, परन्तु जीवानाम् एव प्रलयः. जीवानाम् एव प्रलयः एकः प्रलयः समस्तस्य सृष्टेः समस्तस्याः सृष्टेः प्रलयः अन्यः प्रलयः. एवम् अत्र एते वदन्ति आकाशादीनाञ्च सत्त्वात्, अर्थात् आकाशादीनि भवन्ति एव. सत्त्वम् इत्युक्ते भवन्ति एव, सत्त्वात् इत्युक्ते भवन्ति एव. अत एव अव्यक्तशब्देन अव्याकृतावस्था नोच्यते. अव्याकृतावस्था इत्युक्ते अव्याकृतम्, अव्यक्तम्, अव्याकृतम् इत्युक्ते माया इति वदामः खलु, माया अत्र न स्वीकर्तव्या. नोच्यते किन्तु प्रजापतेः स्वापावस्थैव. प्रजापतेः इत्युक्ते ब्रह्म हिरण्यगर्भब्रह्मणः निद्रावस्था एव अत्र स्वीकर्तव्या इति अत्र विषयः. कस्मात् कारणादि इत्युक्ते पञ्चभूतानि वर्तन्ते एव. पञ्चभूते भूतानां लयः कदा गच्छति इत्युक्ते यदा चतुर्मुखब्रह्मणः अपि सहस्रण शतसंवत्सरं तत्र तस्य जीवनमस्ति खलु, जीवनकालः वर्तते खलु, तस्य अन्तकाले ब्रह्मणः अन्तकाले ब्रह्मणः अन्तकाले एव समस्तस्य सृष्टेः समस्तसृष्टेः तत्र लयः प्रलयः भवति इति अस्माकं ऋषीणां कालगणना. एवम् इदानीं पश्यामः अव्यक्तात् अर्थात् प्रजापतेः निद्रावस्था, ततः व्यक्तयः इत्युक्ते भूतानि, व्यक्तिः इति व्यक्तयः सर्वाः, व्यक्ति इति स्त्रीलिङ्गशब्दः, अत एव सर्वाः इति. सर्वाः व्यक्तयः भूतानि स्थावरजङ्गमानि सर्वाण्यपि, अर्थात् स्थावरजङ्गमानि इत्युक्ते वयं सर्वे जन्तून् जन्तवः अपि, वयं जन्तवः सर्वे जन्तवः ये गच्छन्ति, ये स्थावराणि इत्युक्ते वृक्षाः, गुल्माः इत्यादीनि सर्वाण्यपि स्थावराणि, स्थावरजङ्गमलक्षणानि सर्वाण्यपि. प्रभवन्ति, प्रभवन्ति इत्युक्ते नूतनतया न उत्पद्यन्ते, दे आर् नाट् न्यूली ओरिजिनेटिङ्ग्. परन्तु यत् ह्यः लीनं गतं तदेव इदानीं पुनः प्रभवति. यत् अन्तःकरणं ह्यः रात्रौ लीनं गतं तदेव प्रभाते पुनः प्रभवति, पुनः आविर्भवति. आविर्भावतिरोभव, एवमेव आविर्भावतिरोभव, नश्य नाशः न नाशः नूतनतया उत्पत्तिः इति न, तदेव अन्तःकरणं. कस्मात् कारणात् इति अनन्तरश्लोके शङ्कराचार्याः वदन्ति अनन्तरश्लोकस्य अवतारिकायां, कस्मात् कारणात् स एव पुनः उत्पद्यते, स एव भूतग्रामः, तान्येव भूतानि पुनः पुनः उत्पद्यन्ते कस्मात् कारणात् इति शङ्कराचार्याः पुनः वदन्ति. तत् पश्यामः, अग्रे पश्यामः. इदानीम् अव्यक्तात् व्यक्तयः सर्वाः प्रभवन्ति, उत्पद्यन्ते इत्युक्ते न तु नूतनतया, परन्तु आविर्भवन्ति. यानि ह्यः लीनानि आसन् तान्येव पुनः आविर्भवन्ति इत्येव. यथा मनुष्याणां सुषुप्तावस्थायां भवति, सुषुप्त्यवस्थायां भवति, सुषुप्त्यवस्थानन्तरं पुनः अस्माकं जगत् उत्पद्यते, एवमेव ब्रह्मणः विषये अपि. एवमेव रात्र्यागमे प्रलीयन्ते, रात्र्यागमे पुनः यदा ब्रह्म निद्रावशं गच्छति, ब्रह्मा न तु ब्रह्म अपि तु ब्रह्मा चतुर्मुखब्रह्म निद्रावशं गच्छति,
तदानीं किं भवति रात्र्यागमे प्रलीयन्ते ते सर्वेपि प्रलीयन्ते व्यक्तयः सर्वाः अपि उत्पद्यन्ते प्रलीयं प्रभवन्ति प्रलीयन्ते एवमेव कुत्र प्रलीयन्ते तत्रैव तत्रैव तस्मिन्नेव अव्यक्ते तत्रैव अव्यक्तसंज्ञके अव्यक्तं संज्ञा यस्य इति अव्यक्तसंज्ञकम् अव्यक्तं संज्ञा संज्ञा इत्युक्ते नेम् अव्यक्तं नेम् यस्य दट् विच् इस् काल्ड् अव्यक्त अव्यक्तसंज्ञकम् इत्युक्ते दट् विच् इस् नोन् एस् अव्यक्त अव्यक्तसंज्ञके प्रजापतेः निद्रादशायामेव निद्रावस्थायाम् एव अव्यक्तम् इत्युक्ते अत्र माया इति न स्वीकर्तव्या अव्याकृतं माया इति न स्वीकर्तव्यं प्रजापतेः निद्रावस्था तस्मिन्नेव प्रलीयन्ते एवं वर्षशतं ब्रह्मणः आयुः इति वर्षशतं तस्य कालपरिमितिः कीदृशी इति अस्माभिः ऊहयितुं शक्यते अथवा ऊहयितुं न गुणे यदि गणनां कुर्मः चेत् कर्तुं शक्नुमः किं तत्र कलियुगस्य कालपरिमाणः कथः कथं कालपरिणामं कियान् परिणामः परिमाणः एवमेव द्वापरयुगस्य परिमाणः कः त्रेतायुगस्य परिमाण कालपरिमाणः कः कृतयुगस्य कालपरिमाणः कः सर्वाणि च मिलित्वा किं भवति इन्टु किं तत्र गणनीयं भवति न एक इन्टु हण्ड्रेड् न सह थौसण्ड् इन्टु सहस्रं सहस्रं गुणितं चेत् तत्र ब्रह्मणः अहः कालः अस्माकं कालगणनय इति तत्र विषयः अनन्तरश्लोकं या समयः वर्तते पठतु श्रीनिवास अनन्तरश्लोके इदानीं कस्मात् कारणात् इति शङ्कराचार्याः वदन्ति भूतग्रामः श्रीनिवास तर्हि अहमेव पठामि श्रीनिवासः कुत्रचित् गतवान् भूतग्रामस्स एवायम् भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशः पार्थ प्रभवत्यः रागमे इत्येवं श्लोकः वर्तते यदि वयं पदविभागं पश्यामः चेत् भूतग्रामः इति एकं पदं भूतग्रामः इति एकं पदं सः एव अयं भूतग्राम स एवायं सः एव अयं भूत्वा भूत्वा प्रलीयते रात्र्यागमे इति एकमेव पदम् अवशः पार्थ हे पार्थ इति सम्बोधनं प्रभवन्ति अहरागमे अहरागमे अत्र श्रीकृष्णः किं वदति यः भूतग्रामः इत्युक्ते भूतानां समुदायः समुदायः भूतानां समुदायः भूतसमुदायः अथवा भूतानां समुदायः भूतानि इत्युक्ते न केवलं ह्यूमन् बीङ्ग्स् अपि तु सर्वाणि सर्वे जन्तवः सर्वे प्राणिनः भूतग्रामः स एव अये स एव अयम् अयं भूतग्रामः यत् अस्माकं पुरतः दृश्यमानः वर्तते स एव भूतग्रामः तस्य किं भवति ते भूत्वा भूत्वा प्रलीयते भूत्वा भूत्वा इत्युक्ते पुनः पुनः जन्म प्राप्य पुनः पुनः जन्म प्राप्य जन्म प्राप्य इत्युक्ते पुनः मरणमपि प्राप्य इति जन्म प्राप्य इत्युक्ते जन्मना सह मरणमपि वर्तते खलु भूत्वा भूत्वा अर्थात् मरणं प्राप्य प्राप्यापि पुनः पुनः मरणं प्राप्य प्रलीयते भूत्वा भूत्वा प्रलीयते भूतग्रामः स एव अस्मिन् दिने उत्पद्यन्ते दिना दिनारम्भे उत्पद्यन्ते रात्र्यागमे प्रलीयन्ते पुनः अनन्तरदिने किं प्रभवन्ति अनन्तरदिने प्रलीयन्ति प्रलीयन्ते इत्येवम् अस्माकं चक्रं वर्तते कालचक्रं वर्तते भूत्वा भूत्वा प्रलीयते भूत्वा भूत्वा प्रलीयते रात्र्यागमे प्रलीयते रात्र्यागमे भूत्वा भूत्वा रात्र्यागमे प्रलीयते इति रात्र्य भूत्वा भूत्वा रात्र्यागमे प्रलीयते रात्र्यागमे प्रलीयते प्रभवति अहरागमे रात्र्यागमे प्रलीयन्ते प्रलीयते प्रलीयते इति एक एक एकवचनप्रयोगः प्रयोगः कस्मात् इत्युक्ते भूतग्रामः इति सर्वाणि भूतानि स्वीकृत्य भूतग्रामः इति उक्तवान् खलु अतः भूतग्रामः रात्रौ प्रलीयते भूतग्रामः अहरागमे प्रभवति इत्येवम् अत्र उक्तम् अत्र कस्मात् कारणादि इत्युक्ते शङ्कराचार्याणाम् अवतारिकायां किं लिखन्ति इत्युक्ते न व्यक्तवत् शङ्कराचार्याणां
यतः यं कालपरिच्छिन्नः अत्र युगपर्यन्तं ब्रह्मणा प्रजापतेः विदुः भूतपुरामस एव अयम् तत्र अस्मिन् कम्प्यूटर् मध्ये गीता सूपर् सेट् मध्ये नास्ति अहं पुस्तकं स्वीकृत्य पठामि. भूतग्रामस्य एव अयम् अव्यक्ताद्व्यक्तरात्र्यागमे प्रलीयन्ते भूतग्रामः. शङ्कराचार्याः किं वदन्ति इत्युक्ते भूतग्रामः पूर्वस्मिन् खलु अकृताभ्यागम कृतविप्रणाश दोषपरिहारार्थम् अकृताभ्यागम अत्र एकः विषयः अकृताभ्यागम कृतविप्रणाश दोषपरिहारार्थम् इति एकं कारणम्. तत्र तस्य अर्थः कः? अकृताभ्यागम इत्युक्ते कश्चित् प्राणी कश्चित् मनुष्यः किमपि कर्म करोति किमपि कर्म करोति पुनः तत्र प्रलीयते. कर्मणः फलं नानुभुक्तवान् कर्मणः फलं नानुभुक्तवान् तत्र लीनं गच्छति. यदि अनन्त प्रभातसमये अन्यः जीवः आगच्छति चेत् अस्य किं भवति? इदानीम् अहं किं किमपि पापं वा पुण्यं वा कृतवान् अस्मि. ब्रह्मणः दिनानन्तरं दिवसानन्तरम् अहं तत्रैव मम प्रलयः गच्छति. अनन्तरं नूतनतया अन्यः जीवः प्रविशति चेत् मम विषये यद्यपि अहं पापी पापस्य फलं न प्राप्तवान् यद्यपि अहं पुण्यवान् पुण्यस्य फलं न प्राप्तवान् अर्थात् कृतस्य प्रणाशः भवति. यत् कर्म मया कृतं तस्य कृतस्य कर्मणः प्रणाशः तस्य कर्मणः प्रणाशः जातः. एवमेव अकृतस्य पापस्य फलमपि प्राप्नोति अस्मिन् जन्मनि अथवा पुनः अन्यस्मिन् जन्मनि किं भवति? अन्यस्मिन् जन्मनि यदि पुण्यस्य फलं न भवति अत्र सृष्टौ किं पश्यामः तत्र विभिन्नाः पुरुषाः सन्ति विभिन्नाः जनाः सन्ति. कश्चित् पङ्गुः भवति कश्चित् कर्णः भवति कश्चित् सम्पूर्ण अन्धः भवति कश्चित् बधिरः भवति कश्चित् धनी भवति कश्चित् दरिद्रः भवति. एवं सर्वे सर्वविधाः जनाः सन्ति. एवमेव कश्चित् शूकरजन्म प्राप्नोति कश्चित् शुनकजन्म प्राप्नोति कश्चित् वृश्चिकजन्म प्राप्नोति इत्येवं वर्तते खलु. अत्र किं भवति? परमात्मनः अथवा ब्रह्मणः पार्शियालिटीस् तत्र वैषम्यनैर्घृण्य प्रसङ्गः वर्तते. वैषम्यं कस्मिन् विषये कस्मिंश्चित् विषये वैषम्यं वर्तते कस्मिंश्चित् विषये रागः प्रेम वर्तते इत्येवं वक्तव्यं भवति. अतः तस्य परिहारार्थम् अत एव अकृत अभ्यागमः अकृतस्य आगमः कृतस्य प्रणाशः तस्य दोषः भवति. ब्रह्मणः अपि दोषः भवति ब्रह्मविषये. ब्रह्म एवं करोति चेत् हैलि इन्जुडिशियस् ब्रह्म इति वदामः हैलि इन्जुडिशियस् घाट् इति वदामः. एवं न भवति ब्रह्म ब्रह्म इत्युक्ते कर्मफलदाता एव ईश्वरः इति वयं जानीमः खलु. एवम् अकृत परिहारार्थं विधिनिषेधबन्धमोक्षशास्त्रप्रवृत्तिसाफल्यप्रदर्शनार्थम् अर्थात् अस्य अर्थः एवमस्ति. विधिनिषेधशास्त्रं वर्तते एवं करणीयम् एवं न करणीयम् इति शास्त्रं वर्तते. यदि अहं पुण्यात्मा सर्वाणि पुण्यकर्माणि कृतवान् परन्तु तत्र गत्वा प्रलयं गतवान् अनन्तरं च अनन्तरः कश्चित् पापी वर्तते सर्वाणि पापकर्माणि कृतवान् तत्र गत्वा तत्र ब्रह्मणः रात्र्यागमे प्रलयं गतवान् तदा किं भवति? तस्यापि मुक्तिः वर्तते ममापि मुक्तिः भवति इति चेत् मोक्षशास्त्रस्य अनर्थक्यं भवति. बन्ध तत्र मोक्षशास्त्रस्य एवमेव किं विधिनिषेधशास्त्रस्य विधि अयं विधि निषेध विधिनिषेधशास्त्रस्य अनर्थक्यं भवति. अनर्थक्यं मीन्स् इट् बिकम्स् यूस्लेस्. विधिनिषेधशास्त्र सर्वाणि शास्त्राणि यूस्लेस् भवन्ति अनर्थकानि भवन्ति. अतः तन्निवारणार्थं तत् निवारणीयम्. एवमेव प्रदर्शनार्थम् अविद्यादिक्लेशमूलकर्माशयवशाच्च कर्म आशयः तु वर्तते न केवलम् अस्मिन् जन्मनि परन्तु प्राक् अनेकेषु जन्मसु बहूनि कर्माणि अहं कृतवान् तेषां फलम् अनुभोक्तव्यं पुण्यं वा पापं वा अनुभोक्तव्यं भवति. एवं कर्माशयवशाच्च भूतग्रामः भूत्वा प्रलीयते. अत एव अस्माकं सिद्धान्ते कर्मसिद्धान्तः इति वर्तते खलु अस्माकम् उपनिषत्
सिद्धान्ते कर्मसिद्धान्तः इति कस्मात् कारणात् कर्मसिद्धान्तः स्वीकृतः इत्युक्ते कृतप्रणाश कृताभ्यागम प्रसङ्गः मास्तु इति शास्त्राणाम् अनर्थक्यं मास्तु इति कारणात् पुनर्जन्म इति स्वीकर्तव्यं भवति इति अधुना बहवः यूट्यूब् मध्ये अपि शार्ट् टाक्स् ददति अनेके जनाः शार्ट् टाक्स् ओ पुनर्जन्म पुनर्जन्म अस्ति पुनर्जन्म अस्ति अस्मिन् देशे एवं जातम् अस्मिन् जेते देशे एवं जातम् इति वदन्ति परन्तु शास्त्रं किं किं वदति इति ते न वदन्ति परन्तु शास्त्रं कस्मात् कारणात् कर्मसिद्धान्तम् अङ्गीकृतवत् इत्युक्ते एतानि कर्म सर्वाणि सन्ति एवमेव पूर्वमपि वयं दृष्टवन्तः तत्र पास्ट् लैफ् रिग्रेशन् इति पास्ट् लैफ् रिग्रेशन् इति तस्मिन् विषये अपि कश्चित् श्लोकः अस्माभिः दृष्टः पञ्च पतञ्जलेः सूत्रमपि वर्तते पतञ्जलेः सूत्रमपि तत्र सूत्रं झटिति न स्मरामि एकवारं मया उक्तमासीत् एवम् एतानि सर्वाण्यपि तत्र वर्तन्ते पास्ट् लैफ् रिग्रेशन् यदि अस्माकं चित्तवृत्तीनां विषये यदि वयं संयमं कुर्मः चेत् चित्तवृत्तिनिरोधसमये संयमं कुर्मः चेत् तदानीं पुनः बाल्यकाले एवमासीत् बाल्यकाले कथम् अभवत् इत्यस्मिन् विषये वयं चिन्तनं कुर्मः चेत् शनैश्चनैः पूर्वजन्मसु किं जातम् इत्यपि वयं ज्ञातुं शक्नुमः इति तत्र पतञ्जलिसूत्रेषु वर्तते अस्माकं सिद्धान्तेपि अस्माभिः दृष्टम् एकवारम् एवम् एतानि कारणानि अतः इदं पुस्तकं तु भगवद्गीताशाङ्करभाष्यं तत्र बेल्लंकोण्डरामरायकवि इति महान् पण्डितः तेन लिखिता टीका अपि वर्तते अस्मिन् विषये तेन महाशयेन रामरायमहाशयेन लिखिता टीका अपि वर्तते तत्र टीका अपि सुन्दरा अत्यन्तं सुलभा टीका वर्तते भूतग्रामं ततश्च शास्त्राचार्योपदेश ओके एतत् सर्वं मया उक्तमेव एतत् सर्वं मया टीकायां यद्वर्तते तत् तस्य टीकायाः अपि टीकामपि लघुरूपेण अहं उक्तवान् एवं भूतग्रामः स एव भूतग्रामः पुनः पुनः भूत्वा भूत्वा परं जन्म प्राप्य मरणं प्राप्य जन्म प्राप्य मरणं प्राप्य तत्रैव प्रलीयते स एव रात्र्यागमे प्रलीयते पुनः अहरागमे पुनः प्रभवति अन्यत् कारणमपि वर्तते एकं वाक्यं मया न पठितं वैराग्यप्रदर्शनार्थम् इति वैराग्यप्रदर्शनार्थं वैराग्यं कथं प्रदर्शयति इत्युक्ते अरे एतत् सर्वं किम् अहं संसारचक्रे स्थितोऽस्मि संसारचक्रे मग्नोऽस्मि यदि संसारचक्रम् अतीत्य मया ब्रह्म प्राप्तव्यं चेत् किं करणीयम् इति मनुष्यः चिन्तयति यस्य यदि मनुष्यस्य यत्किञ्चित् ज्ञानं भवति चेत् विवेकः भवति चेत् विवेकवान् पुरुषः सः कश्चित् चिन्तयति अरे एतत् सर्वमपि मया चिन्तनीयम् इति वैराग्यं भवति काल अस्मात् चक्रात् मुक्तिः प्राप्तव्या इत्येवं सः चिन्तयति अत एव वैराग्यप्रदर्शनार्थम् इति कारणानि दत्तानि भूतग्रामः स एव भूतग्रामः रात्र्यागमे प्रलीयते अहरागमे इत्युक्ते अह्नः आगमः अहरागमः अहरागमे पुनः प्रभवति इति अयं श्लोकः अत्र विरमामः कश्चित् प्रश्नः वर्तते वा श्रीनिवास धन्यवादः आचार्य प्रश्नाः न सन्ति आचार्य तर्हि अत्र इदानीं विरमामः हरिः ओं तत्सत्